हरि ओम नमो नमः। सर्वेभ्यः नमस्कारः स्वागतम्। शुभ संध्या। सरस्वती वंदनां कुर्मः। दिव्यांशी वदति ओम सरस्वती नमस्तुभ्यं वरदे कामरूपिणी। ॐ सरस्वति नमस्तुभ्यं वरदे कामरूपिणी। विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। नमस्ते शारदे देवी काश्मीरपुरवासिनी। नमस्ते शारदे देवी काश्मीरपुरवा त्वामहं प्रार्थये नित्यम्। त्वामहं प्रार्थये त्वाम् नित्यं। त्वाम् अहं प्रार्थये नित्यम्। त्वाम् अहं प्रार्थये नित्यं। सिद्धिर्भवतु मे सदा। सिद्धिर्भवतु मे सदा। रत्नाकराधौतपदाम् रत्नाकराधौतपदाम् हिमालयकिरीटिनीम्। हिमालयकिरीटिनीम् ब्रह्मराजर्षिरत्नाढ्याम् वर्मराजर्षिरत्नाढ्याम् ब्रह्मराजर्षिरत्नाढ्याम् ब्रह्मराजर्षिरत्नाढ्याम् वन्दे भारतमातरम्। वन्दे भारतमातरम्। पठामि संस्कृतं नित्यम्। पठामि संस्कृतं नित्यम्। वदामि संस्कृतं सदा। वदामि संस्कृतं सदा। ध्यायामि संस्कृतं सम्यक्। ध्यायामि संस्कृतं सम्यक्। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। जी समीर महोदय वदतु अग्रे। संस्कृतस्य प्रचाराय संस्कृतस्य प्रचाराय नैजं सर्वं ददाम्यहम्। नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते ह्यजन्। संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये। आत्मानम् आहूतं मन्ये। आत्मानम् आत् आत्मानम् आत्मानमाहुतं मन्ये। आत्मानम् आहूतं मन्ये। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। शोभनम्। दिव्यांसि गीतं गायतु। संस्कृतेन पाठनम् संस्कृतेन पाठनम् संस्कृताय जीवनम्। संस्कृताय जीवनम् संस्कृतेन पाठनम् संस्कृतेन पाठनम् संस्कृताय अर्पणम्। संस्कृताय अर्पणम्। एकैकपदमपि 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 निक्षिपाम तत्पथे। निक्षिपाम तत्पथे। प्रत्यूहकण्टकम् प्रत्यूहकण्टकम् उत्खनाम तत्पथे। उत्खनाम तत्पथे। लक्ष्यमुन्नतं तदा लक्ष्यमुन्नतं तदा प्राप्नुयाम तत्पथे। प्राप्नुयाम तत्पथे। संस्कृतेन पाठनम् संस्कृतेन पाठनम् संस्कृताय जीवनम्। संस्कृताय जीवनम्।
संस्कृतेन पाठनं संस्कृतेन पाठनं संस्कृताय अर्पणम् संस्कृताय अर्पणम् चिन्तितं व्रतमिदं चिन्तितं व्रतमिदं न त्यजाम जीवने न त्यजाम जीवने स्वीकृतं व्रतमिदं स्वीकृतं व्रतमिदं न त्यजाम जीवने न त्यजाम जीवने परजनैरपि व्रतं परिजनैरपि व्रतं कारयाम जीवने कारयाम जीवने संस्कृतेन पाठनं संस्कृतेन पाठनं संस्कृताय जीवनम् संस्कृताय जीवनम् संस्कृतेन पाठनं संस्कृतेन पाठनं संस्कृताय अर्पणम् संस्कृताय अर्पणम् संस्कृतेन चिन्तनं संस्कृतेन चिन्तनं मानसोल्लासनम् मानसोल्लासनं संस्कृतेन लेखनं संस्कृतेन लेखनं सर्वकार्यसाधनम् सर्वकार्यसाधनं संस्कृतेन भाषणम् संस्कृतेन भाषणं भरतवर्षभूषणम् भरतवर्षभूषणम् संस्कृतेन पाठनम् संस्कृतेन पाठनं संस्कृताय जीवनम् संस्कृताय जीवनम् संस्कृतेन पाठनम् संस्कृतेन पाठनं संस्कृताय अर्पणम् संस्कृताय अर्पणम् संस्कृताय जीवनम् संस्कृताय जीवनम् संस्कृताय अर्पणम् संस्कृताय अर्पणम् अस्माकं जीवनं संस्कृताय भवतु। पुनः अस्माकं समर्पणम् अपि संस्कृताय। संस्कृताय अर्थात राष्ट्राय। संस्कृतकार्यम् ईश्वरीयं कार्यं, राष्ट्रीयं कार्यम्। अतः संस्कृताय जीवनं, राष्ट्राय जीवनम् इति। अस्माकं देशः भारतं, भारताय अस्माकं जीवनं, भारताय अस्माकं समर्पणं भवतु इति गीतस्य भावः। अस्तु, ह्यः वयम् एतत् पठितवन्तः। एतस्य पुनः अभ्यासं कुर्मः अद्य अथवा अग्रे पठामः। कः विचारः? समीर महोदय, किम् इच्छति भवान्? अभ्यासम् इच्छति वा अग्रिमं पाठम् इच्छति? समीर जी, जी बोलिए। गत पाठस्य पुनः अभ्यासम् इच्छति? नास्तु। दिव्यांशी किम् इच्छति? नूतनं पाठं? नहीं, नूतनं पाठं पठितुम् इच्छति अथवा अभ्यासम् इच्छति? नूतनं पाठम्। एतस्य अभ्यासः न आवश्यकः? अस्तु, तर्हि नूतनं पाठयामि, चिन्ता मास्तु। इतः प्रारम्भं कुर्मः। पठतु महोदय, समीर महोदय पठतु। सः बालकः, ते बालकाः, एषः युवकः, एते युवकाः। इदानीम् एवं कुर्मः। एकं वाक्यं समीर महोदय पठति, एकं वाक्यं दिव्यांशी पठति। चलति तथापि? पठन्तु। सा महिला
हम्म, ताः महिलाः। उत्तमम्। एषा बालिका, एताः बालिकाः। तत् हम्म, पुष्पं, तानि पुष्पाणि। एतत् पुस्तकम्, एतानि पुस्तकानि। भवान् सज्जनः, भवन्तः सज्जनाः। भवती लेखिका, भवत्यः लेखिकाः। अहं भारतीयः, वयं भारतीयाः। अहं भारतीयः, वयं भारतीयाः, भारतीयः, भारतीयाः। अहं भारतीयः, वयं भारतीयाः। भारतीयः, भारतीयः, अहं भारतीयाः। अहं भारतीयः, वयं भारतीयाः। तत्र दीर्घं करोतु, भवान् ह्रस्वं करोति। भवान् किं वदति? भारतीयः एवं वदति, भारतीयः, भारतीयः एवम्। अस्तु, अग्रे। अहं हम्म, अग्रे वदन्तु। एकवचनं, बहुवचनं। सः बालकः, हम्म, ते बहुवचनं। बालकाः। उत्तमं। सः दिव्यांश, द्वितीयं दिव्यांशी वदति। एकम् एकं सः कृत्वा। सः सज्जनः, ते सज्जनाः। उत्तमं। समीर जी। सा जननी, ताः जनन्याः। जनन्यः। ताः जनन्यः। हम्म, सा भगिनी, ताः भगिन्यः। उत्तमम्। एषा कन्या, एताः कन्याः। उत्तमम्। सः पुरुषः, ते पुरुषाः। एषः दुष्टः, एते दुष्टाः। तत् पुष्पं, तानि पुष्पाणि। उत्तमम्। एतत् वनम्, एतानि वनानि। शोभनम्। एषा नासिका, एताः नासिकाः। एतत् मुखम्, एतानि मुखानि। तत् फलं, तानि फलानि। एतत् सङ्गणकम्, एतानि सङ्गणकानि। एषा कूपी, एताः कूप्यः। ताः घट्यः, सा घटी, ताः घट्यः। सा घटी, ताः घट्यः। सम्यक्। एषः दर्पणः, एताः दर्पणाः। एते दर्पणः। एते एते दर्पणाः। उत्तमम्। सा एतत् पर्णम्, एतानि पर्णानि। सः सः आसन्दः, ते आसन्दाः। तत् पुस्तकं, तानि पुस्तकानि। एषः वृक्षः, एते वृक्षाः। उत्तमम्। अग्रे। अग्रे वदामः। प्रारम्भं करोतु महोदय। सः बालकः,
ते बालकाः। सम्यक्। सः नागरिकः, ते नागरिकाः। एषा भगिनी, एताः भगिन्यः। भगिन्यः। एताः भगिन्यः। सा नासिका, ताः नासिकाः। तत् चित्रं, तानि चित्राणि। एतत् छात्रम्, छत्रं, छत्रं, छत्रं। एतत् छत्रम्, एतानि छत्राणि। उत्तमम्। एषः महोदयः। महोदयः, एते महोदयः। एषः महोदयः, एते महोदयाः। सा बालिका, ताः बालिकाः। सम्यक्। तत् द्वारं, तानि द्वाराणि। एता भगिनी, एषा एषा भगिनी, एषा। एषा भगिनी, एताः भगिन्यः। उत्तमम्। सः पिञ्ज, ते सः पिञ्जा। पिञ्जः, ते पिञ्जः। सः पिञ्जः, ते पिञ्जाः। उत्तमम्। एषा चिटिका, चीटिका, अत्र दोषः अस्ति। ए- चीटिका। एषा चीटिका, एताः चीटिकाः। उत्तमम्। जी समीर जी, शीघ्रं शीघ्रं वदतु। भवान् माइक उद्घटितम् एव स्थापयतु। वारं वारं माइक ऑफ ऑन न करोतु। एकवारम् सा, अस्तु आचार्य, सा गायिका, ताः गायिकाः। उत्तमम्। एषः अग्रजः, एते अग्रजाः। सः स्यूतः, स्यूतः, स्यूतः। स्यूतः। सः स्यूतः, ते स्यूताः। सा सञ्चिका, ताः सञ्चिकाः। सा देवी, ताः देव्यः। तत् वस्त्रम्। एतत् वस्त्रम्, तत्। एतत् वस्त्रम्, तानि वस्त्राणि। एषा द्रोणी, एताः द्रोण्यः। भवान् लेखकः, भवन्तः। भवन्तः लेखकाः। सम्यक्। भवतः सेविकाः। अहम्, भवत्याः। हरि ओम्। 21। अहं छात्रः। अहं छात्रः, वयं छात्राः। भवती सेविका, भवती, भवन् भवती। भवती सेविका, भवत्यः सेविकाः। उत्तमम्। अहं भारतीयः, वयं भारतीयाः। शोभनम्। भवान् धीवर, भवन्तः धीवराः। भवान् धीवरः। भवान् धीवरः, भवन्तः एषः धीवराः। शर्मा एषः जी। धी एषः धीवरः। तत् नगरं, एते तानि धीवराः। एते बहुवचनं। धीवरः। तत् नगरं, तानि नगराणि। उत्तमम्।
भवान् आत्मीयः भवती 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 आत्मीया भवान् आत्मीय भवत्यः भवत्यः आत्मीयः न न न स्त्रीलिङ्गे अस्ति भवती आत्मीया भवत्यः आत्मीयाः भवान् पुल्लिङ्गे किं भवति भवान् आत्मीयः भवन्तः आत्मीयाः भवान् भवन्तः भव भवती भवत्यः एवं भवती आत्मीया भवत्यः आत्मीयः आत्मीयाः अग्रे भवती प्रतिवेशिन्यः भवती प्रतिवेशिनी भवती प्रतिवेशिनी भवत्यः प्रतिवेशिन्यः उत्तमम् तत् नगरं तानि हरिओम नगराणि हरिओम अत्र अस्ति एषा एषा दूरवाणी एताः दूरवाण्यः सा जननी ताः जनन्यः उत्तम भवान् भवन्तः पुल्लिङ्गे भवान् छात्रः भवन्तः छात्राः भवान् भारतीयः भवन्तः भारतीयाः भवान् देशभक्तः भवन्तः देशभक्ताः अस्तु भवती बालिका भवत्यः बालिकाः भवती छात्रा भवत्यः छात्राः भवती महिला भवत्यः महिलाः भवती सखी भवत्यः सख्यः भवती जननी भवत्यः जनन्यः भवती गृहिणी भवत्यः गृहिण्यः भवान् भवन्तः भवती भवत्यः अहं वयम् अहं भारतीयः वयं भारतीयाः अहं शिक्षकः वयं शिक्षकाः अहं नागरिकः वयं नागरिकाः अहं गायकः वयं गायकाः अस्तु इदानीं पश्यन्तु वानरः वानराः वानरः वानराः कति वानराः कति वानराः वानरः वानराः कति वानराः एकं द्वे त्रीणि चत्वारि पञ्च षट् षड् वानराः कति वानराः श्रूयते वा दिव्यांसी श्रूयते जी वदतु कति वानराः षट् वानराः उत्तमं फलं फलानि कति फलानि फलं फलानि बहूनि फलानि सन्ति अस्तु दण्डः दण्डाः कति दण्डाः चत्वारि दण्डाः चत्वारः दण्डाः दण्डः दण्डाः छात्रः छात्राः अस्तु देवी भुजाः भुजाः अष्टभुजाः अस्तु छात्राः कति छात्राः 10 छात्राः कति छात्राः 10 छात्राः इदानीं प्रश्नं कुर्मः कति कति छात्राः कति नगराणि एवं प्रश्नान् कुर्मः उत्तरम् अपि प्रश्नम् अपि प्रथमं प्रश्नं कुर्मः पुनः उत्तरं वदामः जी दिव्यांशी वदतु एकम् एकं वदामः कति छात्राः सन्ति 10 छात्राः सन्ति उत्तमम् कति नगराणि नगराणि सन्ति कति नगराणि सन्ति कति नगराणि सन्ति 5 नगराणि सन्ति कति पुस्तकानि सन्ति 4 पुस्तकानि सन्ति
कति नेत्राणि नेत्राणि, सन्ति? कति नेत्राणि सन्ति? कति नेत्राणि सन्ति? त्रीणि नेत्राणि सन्ति। त्रीणि, त्रीणि। कति नेत्राणि सन्ति? त्रीणि नेत्राणि सन्ति। उत्तमम्। कति अध्यापकाः सन्ति? 9 अध्यापकाः सन्ति। उत्तमम्। कति भगिन्याः सन्ति? 8 भगिन्याः सन्ति। कति महिलाः सन्ति? 6 महिलाः सन्ति। उत्तमम्। कति आसन्दाः सन्ति? 7 आसन्दाः सन्ति। कति बालिकाः सन्ति? 6 बालिकाः सन्ति। कति देव्यः सन्ति? 5 देव्यः सन्ति। उत्तमम्। अस्ति सन्ति, अस्ति सन्ति, एकवचने अस्ति, बहुवचने सन्ति। अंगुली अस्ति, अंगुल्यः सन्ति, अस्ति सन्ति। बालकः अस्ति, बालकाः सन्ति। बालिका अस्ति, बालिकाः सन्ति। वदामः। अध्यापकः अस्ति, अध्यापकाः सन्ति। समीर जी। अध्यापकः अस्ति, अध्यापकाः अस्ति, सन्ति। शनैः शनैः क्षमा वदतु। अध्यापकः अस्ति, अध्यापकाः सन्ति। अस्तु, अध्यापकः अस्ति, अध्यापकाः सन्ति। उत्तमम्। भाषा अस्ति, भाषाः सन्ति। उत्तमम्। कूपी अस्ति, कूप्यः सन्ति। शोभनम्। छत्रम् अस्ति, छत्राणि सन्ति। शोभनम्। गीतम् अस्ति, गीतानि सन्ति। शोभनम्। सेवकः अस्ति, सेवकाः सन्ति। शोभनम्। सङ्गणकम् अस्ति, सङ्गणकानि सन्ति। पुस्तकम् अस्ति, पुस्तकानि सन्ति। पादुका अस्ति, पादुकाः सन्ति। सन्ति। भगिनी अस्ति, भगिन्यः सन्ति। उत्तमम्। जननी अस्ति, जनन्याः सन्ति। जनन्यः। जननी अस्ति, जनन्यः सन्ति। उत्तमम्। तडागः अस्ति, तडागाः सन्ति। अनुजः अस्ति, अनुजाः सन्ति। राक्षसः अस्ति, राक्षसाः सन्ति। समीचीनम्। देवः अस्ति, देवाः सन्ति। राज्यम् अस्ति, राज्यानि सन्ति। शोभनम्। भवान् अस्ति, भवन्तः सन्ति। उत्तमम्। भवती अस्ति, भवत्यः सन्ति। शोभनम्। शाटिका अस्ति, शाटिकाः सन्ति। उत्तमम्। यानम् अस्ति, यानानि सन्ति। उत्तमम्। अस्ति सन्ति। चषकः अस्ति, कः अस्ति? दिव्यांशी, कः अस्ति? चषकः अस्ति। चषकः अस्ति। चषके जलम् अस्ति। चषकः अस्ति, जलम् अस्ति। जलं कुत्र अस्ति? जलं चषके अस्ति। चषके। चषकः चषके। जलं कुत्र अस्ति? जलं चषके अस्ति। चषकः चषके। चषकः अस्ति, दुग्धम् अस्ति। दुग्धं कुत्र अस्ति? दुग्धं चषके अस्ति। दुग्धं कुत्र अस्ति? दुग्धं चषके अस्ति। चषकः
चषके हस्तः दण्डः दण्डः हस्ते अस्ति दण्डः कुत्र अस्ति दण्डः हस्ते अस्ति चषकः चषके हस्तः हस्ते दीपः कुत्र अस्ति दीपः हस्ते अस्ति अस्तु हस्तः हस्ते चषकः चषके देवालयः देवालये दिव्यांशी चषकः चषकः चषके देवालयः देवालये देवालयः देवालये चमसः चमसे चमसः चमसे विद्यालयः विद्यालये विद्यालयः विद्यालये विद्या नास्ति महोदये विद्या अस्ति विद्या विद्या न भवति विद्यालयः भवति विद्यालयः विद्यालये उत्तमं हा शर्मा जी वदतु स्यूतः स्यूते स्यूतः स्यूते आसन्दः आसन्दे आसन्दः आसन्दे अग्रे मार्गः मार्गे प्रकोष्ठः प्रकोष्ठे उत्तमं दिव्यांश आपणः आपणः आपणे भोजनालयः भोजनालये भोजना नास्ति चल भोजना भोजन भोजनालयः भोजनालयः भोजनालये उत्तमं चलच्चित्रालयः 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 चलच्चित्रालये उत्तमं शर्मा जी घटः घटः घटे वृक्षः वृक्षे कुटीरः कुटीरे कुटीरः कुटीरः कुटीरे पुस्तकालयः पुस्तकालये पुस्तकालयः नास्ति पुस्तकालय त पूर्णं वदतु पुस्तकालयः पुस्तकालयः पुस्तकालये पुनः एकवारं वदन्ति वा स्वयं चषकः चषके चषकः प्रियो चषकः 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 चषके चमसः चमसे चमसे देवालयः यदि भवान् चमसः वदति चमसः यदि चिन्तयतु यदि भवान् चमसः वदति चमसः अत्र मकारा अर्धं भवति तदा किं वदिष्यति अभी तो मकारा पूर्णम् अस्ति न अधुना तु पूर्णम् अस्ति यदि अर्धं भवति अर्धः भवति तदा किं वदिष्यति चमसः चमसः पूर्णम् अस्ति तथापि चमसः तर्हि पूर्णम् अस्ति वा अर्धम् अस्ति वा चमसः अग्रे वदतु देवालयः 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 देवालये देवालयः देवालये देवालयः देवालयः देवालये भवान् ल्यः वदति चेत् ल अर्धं भवति ल्यः भवति अस्तु अस्तु देवालयः देवालयः देवालये पश्यतु द दे ए मात्रा अस्ति तर्हि दे दे देवालयः देवालयः देवालये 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 विद्यालयः विद्यालये उत्तमं स्यूतः स्यूते आसन्दः आसन्दे मार्गः मार्गे प्रकोष्ठः प्रकोष्ठे आपणः आपणे भोजनालय भोजनालयः भोजनालये
भोजनालयः भोजनालये चलचित्रालयः चलच्चित्रालयः चलच्चित्रालये चलचित्रालयः चलचित्रालये घटः घटे वृक्षः वृक्षे कुटीरः कुटीरे पुस्तकालयः पुस्तकालये पुस्तकालये। दिव्यांशी अपि पठति एकवारं शीघ्रं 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 शुद्धं शुद्धं। चषकः चषके चमसः चमसे देवालयः देवालये विद्यालयः पश्यतु भवती विद्यालये वदति विद्यालये बी वदति बी अस्ति वा विद्या अस्ति वा विद्यालयः विद्यालये स्यूतः स्यूते आसन्दः आसन्दे मार्गः मार्गे प्रकोष्ठः प्रकोष्ठे आपणः आपणे भोजनालयः भोजनालये चलचित्रालयः चलचित्रालये घटः घटे वृक्षः वृक्षे कुटीरः कुटीरे पुस्तकालयः पुस्तकालये। उत्तमं। स्थालिका अस्ति स्थालिका स्थालिकायां भोजनम् अस्ति स्थालिकायां भोजनम् अस्ति भोजनं कुत्र अस्ति भोजनं स्थालिकायाम् अस्ति स्थालिका स्थालिकायां मेला मेला जनाः जनाः मेलायां सन्ति जनाः कुत्र सन्ति जनाः मेलायां सन्ति स्थालिका स्थालिकायां मेला मेलायां नदी नौका नौका कुत्र अस्ति नौका नद्याम् अस्ति नदी नद्याम् अस्तु नौका नदी नद्याम् अस्ति जनाः यात्रिकाः नौकायां सन्ति जनाः कुत्र कस्यां सन्ति जनाः नौकायां सन्ति नौका नौकायां नदी नद्यां तरणि अपि वदामः तरणि तरिण्याम् अस्तु स्थालिका स्थालिकायां मेला मेलायां नदी नद्यां तरिणी तरिण्यां पुष्करिणी पुष्करिण्यां पुष्करिणी अपि वदन्ति तो संचिका संचिकायां संचिका संचिकायां पत्रिका पत्रिकायां पाठशाला पाठशालायां हाँ वदतु महोदय संचिका संचिकायां दिव्यांशी संचिका संचिकायां पत्रिका पत्रिकायां पाठशाला पाठशालायां नासिका नासिकायां पेटिका पेटिकायां लता लतायां लतायां शर्मा जी लतायां गौशाला गौशाला गौशालायां मेला मेलायां शाखा शाखायां स्थालिका स्थालिकायां स्थालिका स्थालिकायां स्थालिका स्थालिकायां प्रवेशिका प्रवेशिकायां अग्निपेटिका अग्निपेटिकायां चीटिका चीटिकायां उत्पीठिका उत्पीठिकायां बालिका बालिकायाम्। उत्तमम्। हाँ दिव्यांशी वदतु इतः वदतु गौशाला
गौशाला गौशालायां, मेला मेलायां, शाखा शाखायां, स्थालिका स्थालिकायां, प्रवेशिका प्रवेशिकायां, अग्निपेटिका अग्निपेटिकायां, चीटिका चीटिकायां, उत्पीठिका उत्पीठिकायां, बालिका बालिकायां। समीर जी वदतु। संच सञ्चिका सञ्चिकायां, पत्रिका पत्रिकायां, पाठशाला पाठशालायां, नासिका नासिकायां, पेटिका पेटिकायां, लता लतायां। समीचीनम्। पश्यतु, नदी नद्यां नद्यां नौका अस्ति। नद्यां नौके स्तः, नद्यां नौकाः सन्ति। नद्यां काः सन्ति? नद्यां नौकाः सन्ति। अस्तु, नौकायां धीवरः अस्ति। नौकायां धीवरः अस्ति। धीवरः, नौकायां धीवरः अस्ति। अंगुली अंगुली अंगुल्याम् अंगुलीयकम् अस्ति। अंगुल्याम् अंगुलीयकम् अस्ति। मुद्रिका अस्ति, अंगुलीयकम् अस्ति। अनामिका अंगुली अस्ति। अनामिका अनामिकायाम् अंगुलीयकम् अस्ति अथवा अंगुल्यां मुद्रिका अस्ति। नदी नद्यां सेतुः अस्ति। सेतुः। अस्तु, दूरवाणी दूरवाण्यां समयः अस्ति। दूरवाण्यां चित्राणि सन्ति। अस्तु, नदी नद्यां नदी नद्यां, राजधानी राजधान्यां, राजधानी राजधान्यां, लेखनी लेखन्यां, भगिनी भगिन्यां, स्थाली स्थाल्यां। हाँ, दिव्यांशी वदतु। राजधानी राजधानी राजधान्यां, लेखनी लेखन्यां, भगिनी भगिनी भगिन्यां, स्थाली स्थाल्यां, सूची सूची सूच्यां, देहली देहल्यां, द्रोणी द्रोण्यां, उत्तमम्। घटी धर्माजी भवान् वदतु। घटी घटी घट्यां, दूरवाणी दूरवाण्यां, नदी नद्यां, कूपी कूप्यां, कूप्यां, अंगुली दूरवाण्यां, पूर्णि नगरी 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 नगर्यां, जननी जनन्यां। श्रवण। अग्रे वदतु। राजधानी राजधानी राजधान्यां, लेखनी लेखन्यां, भगिनी भगिन्यां, स्थाली स्थाल्यां, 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 सूची सूच्यां, देहली देहल्यां, देहली देहली देहल्यां, द्रोणी द्रोण्यां, द्रोण्यां, द्रोणी द्रोण्यं, द्रोण्यां। द्रोणी द्रोण्यां। दिव्यांशी घटी घट्यां, दूरवाणी दूरवाण्यां, नदी नद्यां नद्यां,
नद्यां। नद्यां, हम्म, कूपी, कूप्यां, अंगुली, अंगुल्यां, अंगुल्यां, हम्म, पुनः पूर्णी, पुनः पूरण्यां, नगरी, नगर्यां, जननी, जनन्यां। उत्तम। मंदिरम, किम मंदिरम, गृहम, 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 गृहम अस्ति, किम अस्ति, गृहम अस्ति, गृहे, गृहे किम किम अस्ति, गृहे द्वारम अस्ति, अस्तु, गृहे वातायनम अस्ति, वातायनम, गृहे द्वारम अस्ति, गृहे प्रकोष्ठः अस्ति, गृहे छदी अस्ति, अस्तु, गृहे जलभाण्डागारम् अस्ति, विमानम् अस्ति, विमाने बालः अस्ति, बालः कुत्र अस्ति, बालः विमाने अस्ति, द्वारं कुत्र अस्ति, द्वारं गृहे अस्ति, स्मारकम् अस्ति, समुद्रः, समुद्रे स्मारकम् अस्ति, स्मारके चित्रम् अस्ति, स्मारके प्रतिमा अस्ति, प्रतिमा कुत्र अस्ति, स्मारके, स्मारकं स्मारके, वनम् अस्ति, वने मार्गः अस्ति, मार्गः कुत्र अस्ति, मार्गः वने अस्ति, वनं वने, विमानं विमाने, गृहं गृहे, स्मारकं स्मारके, वृक्षाः सन्ति, वृक्षाः कुत्र सन्ति, वृक्षाः वने सन्ति, अस्तु, नगरं नगरे, वनं वने, यन्त्रं यन्त्रे, वदतु समीर जी, नगरं, नगरं नगरे, यन्त्रं यन्त्रे, मुखं मुखे, गृहं गृहे, पुस्तकं पुस्तके, लोकयानं लोकयाने, पात्रं पात्रे, औषधं औषधे, दिव्या, वनं वनं वने, भवनं भवने, मंदिरं मंदिरे, पुष्पं पुष्पे, विमानं विमाने, चित्रं चित्रे, करवस्त्रं करवस्त्रे, नगरं, नगरं नगरे, यन्त्रं यन्त्रे, मुखं मुखे, गृहं गृहं गृहे, पुस्तकं पुस्तके, लोकयानं लोकयाने, पात्रं पात्रे, औषधं औषधे। उत्तम, शर्मा जी, वनं वने, भवनं भवने, मन्दिरं मन्दिरे, पुष्पं पुष्पे, विमानं विमाने, चित्रं चित्रे, करवस्त्रं करवस्त्रे, शोभनम्, मार्गः मार्गे, पुल्लिङ्गं, मार्ग शब्दः अकारान्त पुल्लिङ्गः, ये केऽपि पुल्लिङ्ग शब्दाः भवन्ति तेषां सप्तमी विभक्ति एकवचने किं भवति, मार्गे, मार्गः मार्गे, प्रकोष्ठः प्रकोष्ठे, बालकः बालके, एवं आकारान्त स्त्रीलिङ्ग शब्दः भवति, यथा पेटिका बालिका इत्यादिकम्, आ भवति चेत् पेटिकायां स्त्रीलिङ्गं, बालिका बालिकायां, स्थालिका स्थालिकायाम्, ईकारान्त स्त्रीलिङ्ग शब्दः अस्ति चेत् नदी नद्यां, भगिनी भगिन्यां, लेखनी लेखन्यां, जननी जनन्याम्, एवम् अकारान्त नपुंसकलिङ्ग शब्दः अस्ति चेत् भवनं भवने, गृहं गृहे, पुस्तकं पुस्तके, भवनं भवने, द्वारं द्वारे, एवम्। अस्तु, समीचीनं, स्पष्टमस्ति, स्पष्टमस्ति। एकवारं पठामः, मार्गः मार्गे पुल्लिङ्गम्, मार्गः मार्गे पुल्लिङ्गं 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 पुंलिङ्गं
पुल्लिंगम। हम्म, पेटिका पेटिकायां स्त्रीलिंगम। हम्म, नदी नद्यां स्त्रीलिंगम। भवनम भवने नपुंसकलिंगम। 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 तो दिव्यांशी। मार्गः मार्गे पुल्लिंगम। पेटिका पेटिकायां स्त्रीलिंगम। हाँ, नदी नद्यां स्त्रीलिंगम। भवनम भवने नपुंसकलिंगम। नपुंसक नपुंसक। नपुंसक नपुंसकलिंगम। एवम्। अस्तु तर्हि समीचीनम्। इदानीं मिश्रिताभ्यासं कुर्मः। वदतु दिव्यांशी, वदतु। चषकः चषके। एकमेव। मार्गः अत्र एवं क्रमेण वदतु, एवं क्रमेण। वदतु। चषकः चषके। माला माला मालाः मालायां। मालायां। नदी नदी नद्यां। वनं। वनं वने। वने। पश्यतु अत्र कः नियमः आसीत्। अत्र कथम् आसीत् पश्यतु, अत्र कथम् आसीत्। दृष्टवान्, दृष्टवती। इदानीं वदतु। जी समीर जी, वदतु। मार्गः मार्गः मार्गे। पाकशाला पाकशालायां। पाकशालायां। पाकशाला पाकशालायां। तरणी तरण्यां। भवनं भवने। दिव्यांशी। हस्तः हस्तः हस्ते। स्थालिका स्थालिकायां। अंगुली लेखनी अंगुल लेखनी लेखन्यां। पात्रं पात्रे। उत्तम। शर्मा जी। देवालयः देवाल देवालयः देवालयः देवालयः। देवालयः देवालये। पत्रिका पत्रिकायां। अंगुली अंगुल्यां। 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 विमानं विमाने। शोभन। विद्यालयः विद्यालये। सञ्चिका सञ्चिकायां। सूची सूच्यां। पुष्पं पुष्पे। उत्तमम्। अग्रे वदतु। वदतु दिव्यांशी। पेटिका पेटिकायां। जलकूपी जलकूपी जलकूप्यां। शरीरं शरीरे। उत्तमम्। शर्मा जी, एकाम् एकां पङ्क्तिं वदामि। वापी वाप्यां। जलं जले। नदी नद्यां। उत्तमम्। वदतु दिव्यांशी। नौका हम्म, नौकायां। हम्म, महादेशः महादेशायां। महादेशः देशे। देशः देशे। महादे महादेशे। हम्म, भारतं
भारते। समीर जी। मनुष्यः मनुष्ये आसन्दः आसन्दे पुष्पधानी पा पुष्पधा पुष्पधानी पुष्पधान्यां पुष्पा पुष्पाधानी पुष्पाधानी पुष्पाधान्यम पुष्पधानी पुष्पा आ दीर्घं वदतु। पुष्पधानी अस्तु पुष्पा पुष्पधानी पुष्पधान्यां यदा भवान् सम्पूर्णं वदति तदा भवान् किं करोति? पुष्पधान्यं पुष्पधान्यं वदति। पुष्पधान्यं वदति चेत् आ दीर्घः न भवति। अस्तु आकारः दीर्घः करणीयः। पुष्पाधानी पुष्पाधानी पुष्पाधान्यम् एवम्। अरे पुष्पधानी प न वदतु, पा वदतु। पुष्पधान्यां पा पुष्पधानी पा वदतु। पुष्पधानी पुष्पधान्यां पुष्पाधानी पुष्पाधान्यम्। अरे पुष्पधानी पुष्प पुष्पधान्य अ वदतु, अ वदतु, अ आ आ आ प पा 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 पुष्पा पुष्पा पुष्पाधानी पुष्पधानी पुष्पाधान्यम्। पुष्पधान्यां एवम्। अस्तु अग्रे। दर्पणः हम्म, दर्पणे हम्म, तेलंगाना हम्म। तेलंगाना तेलंगानायाम्। तेलंगानायां हम्म, पिञ्जः हम्म, पिञ्जे हम्म। जी शर्मा जी। शांतिपुरम शांति शांति शां- तालव्य शकारः। शांतिपुरम हम्म, शांतिपुरे हम्म। वाराणसी वाराणसी वारण नासी नास्ति, वाराणसी। वाराणसी अत्र नदी द्वयम् अस्ति। वारा जानाति कः अर्थः अस्य वाराणसी शब्दस्य? दो नदी है, द्वयोः नद्योः संगमः अस्ति। तो वरुणा नदी है एक, और दूसरा अस्सी नदी है, अस्सी। वरुणा अस्सी, दोनों का संगम है, तब वाराणसी शब्दः भवति। अस्- हम्म, वाराणसी हम्म, वाराणस्यां हम्म, स्यूतः स्यूते हम्म, प्रवेशिका प्रवेशिकायां घटी घट्यां गृह घट्य शोभनं गृहम्। गृहं गृहे उत्तम। जी शर्मा जी। देवः देवे देवी देव्यां हम्म, मंदिरम मंदिरे हम्म, सुखासनं सुखासने हम्म, आपणः आपणे राज्यं राज्ये हम्म। उत्तर प्रदेशः उत्तर प्रदेश्यां उत्तर प्रदेशः, प्रदेश उत- शब्दः किं लिङ्गम्? स्त्रीलिंग स्त्रीलिङ्ग अस्ति। कथं स्त्रीलिङ्ग? पुल्लिंग पुल्लिंग तर्हि किमर्थं भवान् तत्र अन्यां विभक्तिं योजयति? क्षमा क्षमा कीजिए उत्तर प्रदेशे हम्म, आंध्र प्रदेशः आंध्र प्रदेशे उत्तमम्। उत्तरप्रदेशः उत्तरप्रदेशः उत्तरप्रदेशे, आन्ध्रप्रदेशः आन्ध्रप्रदेशे, एवं शुद्धम् उच्चारणम्। वदतु दिव्यांशी। उत्तरप्रदेशः। उत्तरप्रदेशः उत्तरप्रदेशे उत्तरप्रदेश। आंध्र प्र उत्तरप्रदेशः उत्तरप्रदेशे आंध्रप्रदेशः आंध्रप्रदेशे अस्तु। वदतु भवती, वदतु। रुद्रप्रयागः, सप्तमी विभक्तिं योजयतु। रुद्रप्रयागः रुद्रप्रयागे
पौडी पौडी किं भविष्यति पौड्याम् ई पौड्यां देव्यां घटी घट्यां पौडी पौड्यां पौड्याम् अथवा पौडी जनपदः पौडी जनपदे चमोली चमोल्यां चमोली जनपदः चमोली जनपदे जनपद शब्दं योजयामः चेत् सरलं भवति अस्तु नन्दा देवी किं भविष्यति नन्दा देवी नंदा देवी नंदा देव्यां गौरा देवी गौरा देव्यां देव्यां यात्रा राजजात यात्रा राजजात्र राजजात यात्रायां एवम् अस्तु इदानीं वाक्यं वदामः वयं सप्तमी विभक्तिं पठितवन्तः अधुना अधुना वाक्यं वक्तुं शक्नुमः पुस्तकं स्यूतः अस्ति पुस्तकं कुत्र अस्ति पुस्तकं स्यूते अस्ति स्यूते अस्ति पुस्तकं कुत्र अस्ति पुस्तकं स्यूते अस्ति फलम् अस्ति वृक्षः अस्ति फलं कुत्र अस्ति फलं वृक्षे अस्ति स्यूतः स्यूते वृक्षः वृक्षे एवं वदतु एकमेकं वाक्यं वदतु दिव्यांशी वदतु पुस्तकं कुत्र अस्ति पुस्तकं स्यूते अस्ति फलं कुत्र अस्ति फलं वृक्षे अस्ति शोभनं घटी कुत्र अस्ति घटी हस्ते अस्ति शर्मा जी उत्तमम् आपणः कुत्र अस्ति आपणः नगरे अस्ति नगरे नगरे नहीं नगरे नगर नगर नगरे आपणः नगरे अस्ति जलं कुत्र अस्ति जलं चषके अस्ति चस्के नास्ति चस्के मस्के नास्ति चषकः अस्ति चषके अस्ति जलं कुत्र अस्ति जलं चषके सन्ति सन्ति जलं चषके अस्ति जलं चषके अस्ति मधुः कुत्र कुत्र अस्ति मधु पुष्पे अस्ति पुष्पे मधु कुत्र अस्ति मधु पुष्पे अस्ति उत्तमम् पुष्पं कुत्र अस्ति दिव्यांशी पुष्पं वाटिकायाम् अस्ति उत्तमम् आभरणं कुत्र अस्ति आभरणं कपाटिकायाम् अस्ति आभरणम् इत्युक्ते आभूषणं यथा कुण्डलं हारः एवम् आभरणानि भवन्ति आभूषणानि कपाटिका भवति गृहे कपाटिका जानाति खलु कपाटिका अलमारी भवति खलु गोदरेज की अलमारी उसमें डिजी लॉकर भवति तत्र स्थापयन्ति अस्तु अग्रे शर्मा जी वस्तु कुत्र अस्ति वस्तु वस्तु पेटिकायाम् अस्ति औषधं कूप्याम् अस्ति मषि लेखन्याम् अस्ति उत्तमम् दिव्यांशी विश्वनाथः काश्याम् अस्ति महादेवः वाराणस्याम् अस्ति वाराणस्याम् अस्ति केदारनाथः कुत्र अस्ति केदारनाथः रुद्रप्रयागम् अस्ति रुद्रप्रयागम् अस्ति रुद्रप्रयागे अस्ति बद्रीनाथः कुत्र अस्ति बद्रीनाथः कुत्र अस्ति बद्रीनाथः रुद्रप्रयागे अस्ति रुद्रप्रयागे अस्ति बद्रीनाथ चमोली जनपदे अस्ति गंगोत्री कुत्र अस्ति गंगोत्री गंगोत्री कुत्र अस्ति
देव्यांशी भवती उत्तराखण्डं गच्छतु एकवारं तत्र चारधाम दर्शनार्थं गच्छतु। हाँ? उत्तराखंड राज्यं सुन्दरं राज्यं देवभूमि, अतः तत्र गच्छतु। तत्र पश्यतु केदारनाथः रुद्रप्रयागे अस्ति, बद्रीनाथः कुत्र अस्ति? चमोली जनपदे, चमोल्याम्। और गंगोत्री कस्मिन् जनपदे जानाति? जानाति न जानाति? दिव्यांशी उत्तर न जानाति। उत्तरकाशी जनपदे अस्ति। गंगोत्री यमुनोत्री द्वयमपि उत्तरकाशी जनपदे अस्ति। अस्तु? अस्तु। सम्यक् अस्ति। हा, इदानीं वदामः भक्तः कुत्र अस्ति? भक्तः मन्दिरम् अस्ति। मन्दिरम् अस्ति, मन्दिरे अस्ति। मन्दिरे अस्ति। अग्रे। सैनिकः सीमायाम् अस्ति। उत्तमम्। जननी जननी मातुल्यायाम् अस्ति। मातुलालयः, जैसे विद्यालय कार्यालय, ऐसे ही मातुलालय मामा जी का आलय गृहम। जननी मातुलालये अस्ति। यथा भवत्याः मातुलालयः कुत्र अस्ति जानाति न? जानाति। जानामि। जानामि। कुत्र अस्ति भवत्याः मातुलालयः? कुत्र अस्ति? रुद्रप्रयागे। रुद्रप्रयागे अस्ति, तदेव। अग्रे। अध्यापकः महाविद्यालये पाठयति। महाविद्यालये महाविद्यालये पाठयति। पाठयति पाठयति पाठयति। उत्तमं। शर्मा जी। यानं मार्गे गच्छति। यानं मार्गे गच्छति। नौका नद्यां भवति। जलं चषके अस्ति। चित्राणि सङ्गणके सन्ति। जनकः कार्यालये अस्ति। उत्तमम्। भगिनी पाकशालायां पचति। पाकशालायां पचति, पचति अर्थात भोजनं पचति, कुकिंग, भगिनी पाककार्यं करोति। पाकशालायां पचति। प्रधानमंत्री विदेशे अस्ति। प्रधान नहीं, प्रधानमंत्री, प्रधानमंत्री विदेशे अस्ति। संचालकः सभायाम् अस्ति। मधु पुष्पे अस्ति। प्राणः शरीरे सन्ति। मधु अस्ति, मधु मधु पुष्पे अस्ति। प्राणः शरीरे सन्ति। प्राणाः शरीरे सन्ति। वस्तूनि पेटिकायां सन्ति। वस्तूनि कुत्र अस्ति पश्यतु, अत्र मधु अस्ति, अत्र वस्तूनि। वस्तूनि पेटिकायां सन्ति। उत्तमं। वदतु दिव्यांशी। यानं यानं मार्गे गच्छति। नौका नद्यां भवति। उत्तमम्। जलं चषके अस्ति। चित्राणि सङ्गणके सन्ति। उत्तमम्। जनकः कार्यालये अस्ति। भगिनी पाकशालायां पचति। प्रधानमंत्री विदेशे अस्ति। संचालकः सभायाम् अस्ति। मधु पुष्पे अस्ति। प्राणः शरीरे सन्ति। वस्तूनि पेटिकायां सन्ति। उत्तमम्।
अक्षरधाम मंदिरम कुत्र अस्ति शर्मा जी? अक्षरधाम मंदिरम गांधीनगरम अस्ति। गांधीनगरम अस्ति। नगरम सॉरी देहली देहली देहली। हैं? अक्षरधाम मंदिरम देहली अस्ति। ए राम जी, कथं भवान् वदति? भवतः बुद्धिः अपि कार्यं न करोति। गांधीनगरे। अक्षरधाम मंदिरम कुत्र अस्ति दिव्यांशी? अक्षरधाम मंदिरम गांधीनगरे अस्ति। धाम मंदिरम नास्ति, धाम घाम नास्ति, धाम। अक्षरधाम मंदिरम गांधीनगरे अस्ति। अक्षरधाम मंदिरम गांधीनगरे अस्ति। उत्तमं। संस्थान कार्यालयः कुत्र अस्ति शर्मा जी? संस्थान कार्यालयः देहल्याम् अस्ति। संस्थान, संस्थान नहीं, संस्थान कार्यालयः। संस्थान कार्यालयः देहल्याम् अस्ति। काशी हिंदू विश्वविद्यालयः कुत्र अस्ति? काशी हिंदू विश्वविद्यालयः वाराणस्याम् अस्ति। वाराणस्याम्। वाराणस्याम् अस्ति। वाराणस्याम्। वाराणस्याम्। वदतु दिव्यांशी, काशी हिंदू विश्वविद्यालयः कुत्र अस्ति? काशी हिंदू विश्वविद्यालयः विद्यालयः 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 है, विद्यालयः वाराणस्याम् अस्ति। पुनः वदतु। काशी हिंदू विश्वविद्यालयः वाराणस्याम् अस्ति। उत्तमम्। अग्रे वदतु। विवेकानन्दशिला कन्याकुमार्याम् अस्ति। महाकालः उज्जयिन्याम् अस्ति। उत्तमं। शर्मा जी। जोधपुरम राजस्थाने अस्ति। दक्षिणेश्वरम कोलकातायाम् अस्ति। कोलकातायाम् अस्ति। दक्षिणेश्वरम कोलकातायाम् अस्ति। जगन्नाथ मंदिरम पुर्याम् अस्ति। पुर्याम् अस्ति। बालाजी मंदिरम आंध्र प्रदेशे अस्ति। स्वर्ण मंदिरम अमृतसरे अस्ति। उत्तमं। स्वर्ण मंदिरम। पश्यन्तु, कुरुक्षेत्रम् अस्ति। किमस्ति? कुरुक्षेत्रम्। कुरुक्षेत्रं कुत्र अस्ति? कुरुक्षेत्रं कुत्र? हरियाणा राज्ये अस्ति। हरियाणायां। हरियाणा राज्ये। पश्यन्तु, अत्र पृथ्वी अस्ति। पृथिव्यां वीराः सन्ति। वीरगतिं प्राप्ताः वीराः सन्ति। सुदर्शन चक्रम कुत्र अस्ति दिव्यांशी? रथस्य चक्रम अस्ति, सुदर्शन चक्रम अस्ति। किम अस्ति जानाति? किम अस्ति भो शर्मा जी? हस्ते अस्ति। किम अस्ति हस्ते? सुदर्शन चक्रम वा रथस्य चक्रम वा? रथस्य चक्रम। एषः कः अस्ति? एषः भीष्म पितामहः अस्ति। भीष्म पितामहः कुत्र अस्ति? रथे। रथे अस्ति। चक्रम कुत्र अस्ति? रथे अस्ति।
छत्रं कुत्र अस्ति? रथे अस्ति। रथे अस्ति। उत्तमम्। माला कुत्र अस्ति? माला श्रीकृष्णे अस्ति। कंठे अस्ति। अस्ति। कस्य कंठे अस्ति? कंठे। कस्य कंठे? श्रीकृष्णस्य। श्रीकृष्णस्य कंठे। रथचक्रं कस्य हस्ते अस्ति? श्रीकृष्णस्य हस्ते अस्ति। उत्तमम्। एतत् रथं कस्य? अश्विनः। एतत् रथं श्रीकृष्णस्य। अस्तु। एतत् रथं श्रीकृष्ण भीष्मपितामहः अस्ति। भीष्मपितामहस्य। अस्तु। अस्तु तर्हि अद्य पर्याप्तम्। समयोपि समाप्तः जातः। अग्रे श्वः पठिष्यामः। श्वः पठिष्यामः, परश्वः पठिष्यामः। श्वः एकवारं शान्तिमन्त्रं कुर्मः। शान्तिमन्त्रं वदामः। दिव्यांशी वदतु शान्तिमन्त्रम्। ॐ वदतु शान्तिमन्त्रं वदतु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। उत्तम। नमो नमः। धन्यवादः। शर्मा जी एक बार हम रिकॉर्डिंग ऑफ